प्रतिग्रामसमुद्भूतं द्वारकामयिवासिनं भक्ताभीष्टप्रदं देवं सायिनाथौ न माम्यहम् <laughs> महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमुघ्नरतं सायि नाथं नमाम्यहम् जगदुद्धारणार्धं यो नररूपधरो विभुः योगिनञ्च महात्मानं नमामितम् साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायि नाथौ नमामितम् नरसिंहादिशिष्याणां ददव्योनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम् धनधान्यान् समदृष्टे न पश्यति करुणासागरौ देवौ सायिनाथौ न माम्यहम् समाधिस्तोपि यो भक्ता नवति दार्ददासतौ अञ्चिञ्च महिमानन्तु सायि नमामि नमामितम् अञ्चिञ्च महिमानन्तं नमामि नमामितम् प्रथमं सायिनाथश्च द्वितीयं द्वारकामायि च तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सला पञ्चमं परमात्मा च षष्टिं च शिरिडीवासिने सप्तमं सद्गुरुनाथश्च अष्टमौ अनाथनाथः नवमं निराडम्बरश्च दशमं दत्तावतारकः एतानि दशनामानि त्रिसञ्जपटेन्नरः सर्वकष्टभयान्मुक्तो सायि नाथ प्रियो भवेत् सायि प्रियो भवेत। प्रतिग्रामसमुद्भूतं द्वारकामयिवासिनं भक्ताभीष्टप्रदं देवं सायिनाथौ न माम्यहम् महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमुघ्नरतं सायि नमाम्यहम् जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनञ्च महात्मानं सायिनाथं नमामितम् साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं न यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायि नाथौ नमामितम् नरसिंहादिशिष्याणां दद योनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम् धनधान्यान् दरिद्यानः समदृष्टे पश्यति करुणासागरं देवौ सायिनाथौ नमाम्यहम् माम्यहम् यो भक्ता नवति दार्धदासतौ कञ्चिञ्च महिमानन्तु सायि नमामि नमामितम् अञ्चिञ्च महिमानन्तं नमामि नमामितम् प्रथमं सायिनाथश्च द्वितीयं द्वारकामायि च तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सला पञ्चमं परमात्मा च षष्टिं च शिरिडीवासिने सप्तमं सद्गुरुनाथश्च अष्टमौ अनाथनाथः नवमं निराडम्बरश्च दशमं दत्तावतारकः एतानि दशनामानि त्रिसञ्जपटेन्नरः सर्वकष्टभयान्मुक्तो सायि भवेत् प्रियो भवेत। तिग्रामसमुद्भूतं द्वारकामयिवासिनं भक्ताभीष्टप्रदं देवं सायिनाथो नमाम्यहम् माम्यहम् महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमुघ्नरतं सायि नाथं नमाम्यहम् यो नररूपधरो विभुः योगिनञ्च महात्मानं सायिनाथं नमामितम् साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममं मनुगात्रं च सायिनाथं न यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायि नाथौ नमामितम् नरसिंहादिशिष्याणां ददयोनुग्रहं गुरुः भवबन्धनिहन्तारं सायिनाथं नमाम्यहम् धनधान्यान् दरिद्यानः समदृष्टेन पश्यति करुणासागरं देवौ सायिनाथौ न माम्यहम् समाधिस्तोऽपि यो भक्ता नवतिधार्धदासतु अञ्चिञ्च महिमानन्तु सायि नाथं नमामितम् अञ्चिञ्च महिमानन्तं नमामि नमामितम् प्रथमं सायिनाथश्च द्वितीयं द्वारकामायि च तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सला पञ्चमं परमात्मा च षष्टिं च शिरिडीवासिने सप्तमं सद्गुरुनाथश्च अष्टमौ अनाथनाथः नवमं निराडम्बरश्च दशमं दत्तावतारकः एतानि दशनामानि त्रिसञ्जपटेन्नरः सर्वकष्टभयान्मुक्तो सायि नाथ प्रियो भवेत् प्रियो भवेत। प्रतिग्रामसमुद्भूतं द्वारकामयिवासिनं भक्ताभीष्टप्रदं देवं सायिनाथौ नमाम्यहम् माम्यहम् महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमुघ्नरतं सायि नाथं नमाम्यहम् यो नररूपधरो विभुः योगिनञ्च महात्मानं सायिनाथं नमामितम् साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममम् अनुगात्रं च सायिनाथं न यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायि नाथौ नमामि तम् नरसिंहादिशिष्याणां ददव्यनुग्रहं गुरुः भवबन्धनिहन्तारौ सायिनाथौ नमाम्यहम् धनधान्यान् दरिद्यानः समदृष्टे पश्यति करुणासागरं देवौ सायिनाथौ न माम्यहम् यो भक्ता नवतिधार्धदासतु अञ्चिञ्च महिमानन्तु सायि नमामि नमामितम् अञ्चिञ्च महिमानन्तं नमामि नमामितम् प्रथमं सायि द्वितीयं द्वारकामायि च तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सला पञ्चमं परमात्मा च षष्टिं च शिरिडीवासिने सप्तमं सद्गुरुनाथश्च अष्टमौ अनाथनाथः नवमं निराडम्बरश्च दशमं दत्तावतारकः एतानि दशनामानि नरः सर्वकष्टभयान्मुक्तो सायि नाथ भवेत् प्रियो भवेत। प्रतिग्रामसमुद्भूतं द्वारकामयिवासिनं भक्ताभीष्टप्रदं देवं सायिनाथो नमाम्यहम् माम्यहम् महोन्नतकुले जातं क्षीराम्बुधिसमे शुभे द्विराजं तमुघ्नरतं सायि नाथं नमाम्यहम् जगदुद्धारणार्धं यो नररूपधरो विभुः योगिनञ्च महात्मानं नमामितम् साक्षात्काराञ्च यो लेभे स्वात्मा रामो गुरुर्मुखात् निर्ममनुगात्रं च सायिनाथं न यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति सायि नाथौ नमामि तम् नरसिंहादिशिष्याणां ददयोनुग्रहं गुरुः भवबन्धनिहन्तारौ सायिनाथौ नमाम्यहम् धनधान्यान् समदृष्टे न पश्यति करुणासागरं देवौ सायिनाथौ न माम्यहं समाधिस्तोऽपि यो भक्ता नवतिर्धासतौ अञ्चिञ्च महिमानन्तु नमामि नमामितम् अञ्चिञ्च महिमानन्तं नमामि नमामितम् प्रथमं सायिनाथश्च द्वितीयं द्वारकामायि च तृतीयं तीर्थराजश्च चतुर्थं भक्तवत्सला पञ्चमं परमात्मा च षष्टिं च शिरिडीवासिने सप्तमं सद्गुरुनाथश्च अष्टमौ अनाथनाथः नवमं निराडम्बरश्च दशमं दत्तावतारकः एतानि दशनामानि नरः सर्वकष्टभयान्मुक्तो सायि नाथ प्रियो भवेत् प्रियो भवेत।